Aum. Oh. Aum. Oh. नमो भगवते वासुदेवायुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय गुरुर्ब्रह्मा गुरुर्विष्णो गुरुर्देवो महेश्वरः गुरुसाक्षात्परब्रह्म तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ओम श्रीम ह्रीम सरस्वतीयै नमः ओम श्रीम ह्रीम सरस्वतीयै नमः हरि ॐ तत्सत श्री गुरुभ्यो नमः हरि ओम एवरीवन एंड वेलकम टू अनदर सेशन ऑफ गीता योगा हरि ओम टू ऑल द डिवाइन फॉलोड बैस प्लीज रिपीट इन म्यूटिन कौमारम कौमारम यौवनम यौवनम जरा जरा तथा तथा देह देह अंतर अंतर प्राप्ति ही प्राप्ति ही धीर धीर तत्र तत्र न न मुह्यति मुह्यति देहिनोस्मिन् यथा देहे देहिनोस्मिन् यथा देहे कौमारं यौवनं जरा कौमारं यौवनं जरा तथा देहांतर प्राप्त तथा देहान्तरप्राप्ते धीरस्तत्र न मुह्यति धीरस्तत्र न मुह्यति यथा देहे कौमारं यौवनं जरा देहि नोस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर धीरस्तत्र नमुह्यति तथा देहान्तरप्राप्ते धीरस्तत्र नमुह्यति देहिनोस्था देहे कौमारम यौवनम जरा तथा देहांतर प्राप्तिर धीरस्तत्र न देहिनोस्मिन् यथा देहे कौमारम यौवनम जरा

ದೇಹವುಳ್ಳ ಆತ್ಮನಿಗೆ ಈ ದೇಹದಲ್ಲಿ ಬಾಲ್ಯ ಯೌವನ ಜರಾವಸ್ಥೆಗಳು ಹೇಗೆಯೋ ಹಾಗೆಯೇ ಬೇರೆ ದೇಹದ ಪ್ರಾಪ್ತಿಯೂ ಸಹ ಈ ವಿಷಯದಲ್ಲಿ ಜ್ಞಾನಿಯು ಮರುಳಾಗುವುದಿಲ್ಲ मात्रा मात्रा स्पर्शाः स्पर्शाः तु तु कौन्तेय कौन्तेय शीतः शीतः उष्णः उष्ण सुख सुख दुःख दुःख दाहः दाह आगम आगम अपाइनह अपाइनह अनित्याह अनित्याह ताम ताम तितिक्शस्व तितिक्शस्व भारत भारत मात्रा स्पर्शास्तु कौन्तेय त्रास भर्षास्तु कांते या शीतोष्णा शीतोष्ण दुखा दाहा शीतोष्णा सुखा दुखा दाहा स्थितिक्षस्वभारत तां स्थितिक्षस्वभारत मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमा पायिनो नित्याः तां स्तिक्षस्वभारत आगमा पायिनो नित्याः तां स्तिक्षस्वभारत मात्रा स्पर्शास्तु कौन्तेयः शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्तिक्षस्व भारत मात्रास्पर्शास्तु कौन्तेय शीतोष्ण आगम आगमापायिनो नित्याः तां भारत O son of Kunti, the contact between the senses and the sense objects gives rise to fleeting perceptions of happiness and distress. These are non-permanent and come and go like the winter and summer seasons. O descendant of Bharata, one must learn to tolerate them without being disturbed. ಎಲೈ ಕುಂತಿ ಪುತ್ರನೇ ಇಂದ್ರಿಯಗಳಿಗೂ ವಿಷಯಗಳಿಗೂ ಆಗುವ ಸ್ಪರ್ಶಗಳು ಶೀತೋಷ್ಣಗಳನ್ನೂ ಸುಖ ದುಃಖಗಳನ್ನೂ ಕೊಡತಕ್ಕವುಗಳು ಅವು ಬಂದು ಹೋಗುವ ಸ್ವಭಾವವುಳ್ಳವುಗಳು ಅನಿತ್ಯಗಳು ಆದುದರಿಂದ ಎಲೈ ಅರ್ಜುನ ಅವುಗಳನ್ನು ಸಹಿಸಿಕೊ

सुखं सुखं धीरं धीरं सः सः अमृतत्वाय अमृतत्वाय कल्पते कल्पते यं हिन व्यथयन्त्येते यं हिन व्यथयन्त्येते पुरुषं पुरुषर्षभ पुरुषं पुरुषर्षभ समदुःखसुखं सुखं धीरम् समदुःखसुखं धीरम् सोमृतत्वाय कल्पते सोमृतत्वाय कल्पते यं हि नः व्यथयन्त्येते पुरुषर्षभ यं हि न व्यथयन्त्येते पुरुषम् पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते समदुः सुखं धीरं सोमृतत्वाय कल्पते यं हि नः व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते यं हि न व्याथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्व्याय कल्पते ओ अर्जुन नोबलस्ट अमंगस्ट मेन दैट पर्सन हु इज नॉट अफेक्टेड बाय हैप्पीनेस एंड डिस्ट्रेस एंड रिमेंस स्टेडी इन बोथ ಬಿಕಮ್ಸ್ ಎಲಿಜಿಬಲ್ ಫಾರ್ ಲಿಬರೇಷನ್ ಓ ಅರ್ಜುನ ಮನುಷ್ಯರಲ್ಲಿ ಶ್ರೇಷ್ಠನೇ ಯಾರೂ ಸುಖ ಮತ್ತು ದುಃಖಗಳಿಂದ ಪ್ರಭಾವಿತರಾಗುವುದಿಲ್ಲ ಮತ್ತು ಎರಡರಲ್ಲೂ ಸ್ಥಿರವಾಗಿರುತ್ತಾರೆ ಅವನು ಮುಕ್ತಿಗೆ ಅರ್ಹನಾಗುತ್ತಾನೆ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्ति शान्ति शान्तिः मूकं शान्ति करोति वाचालम् पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरि हियोम तत्सत सर्व श्री कृष्णार्पणमस्तु हरि ओम एवरीवन थैंक यू फॉर जॉइनिंग टुडे हरि ओम थैंक यू ऑल हरि ओम मजी हरि ओम विजय जी पद्मा जी एंड जी